नमस्काराः बन्धवः सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गतादादिप्रकरणे अद्य 32+200तमे पाठे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे आस उपवेशने इति धातोः आङ्गः शाशु इच्छायाम् इति च धातोः रूपाणि निगदितानि। ततः अग्रे वस आच्छादने इत्यारभ्य केषाञ्चित् धातूनां रूपाणि निगद्यन्ते। आच्छादने अर्थे आवरणे अर्थे वस धातुः वर्तते। अदादौ शपो लुग् भवति। सार्वधातुकेषु लकारेषु प्रत्ययानां टेरे त्वं भवति। अयं वस धातुः सेट् वर्तते। अनिट्कारिकासु पाठः वर्तते वसतिः। वसतिर्दहदिः दुहो नहमिः रुहलिः वहिस्तथा। वसतिः इति उच्चारणेन शप विकरण भौवादिकः यः वस धातुः स गृह्यते। स अनिट् वर्तते। अयं तु शप विकरणो नास्ति, लुग् विकरणः अस्ति, अतः अयं सेट् अस्ति। रूपाणि लटि लकारे वस्ते वसाते वसते वस्से वसाथे वध्वे। सकारस्य लोपो भवति धकारे परे धी च। वसे वस्महे वस्महे। लिटि लकारे धातोर्द्वित्वे हलादिशेषे ववस् इति रूपं भवति। तत्र प्रत्यययोजनायां ववसे ववसाते ववसिरे ववसिषे ववसाथे ववसिध्वे ववसे ववसिवहे ववसिमहे। लुटि वसिता वसितारौ वसितारः वसितासे वसितासाथे वसिताध्वे वसिताहे वसितास्वहे वसितास्महे। नृटि वसिष्यते वसिष्येते वसिष्यन्ते वसिष्यसे वसिष्येथे वसिष्यध्वे वसिष्ये वसिष्यावहे वसिष्यामहे। लोटि वस्तां वसातां वसतां वस्व वसाथां वध्वं वसै वसावहै वसामहै। लङि अवस्त अवसाताम अवसत अवस्था अवसाताम अवध्वम अवध्वम। सकार लोपो भविष्यति। अवसि अवस्महि अवस्महि। विधिलिंगि वसीत वसीयाताम वसीरन वसीथाः वसीयाथाम वसीध्वम वसीय वसीवहि वसीमहि। आशीर्लिंगी वसिशिष्ट वसिषीयास्तां वसिषीरन् वसिशिष्ठाः वसिषीयास्तां वसिषीध्वं वसिषीय वसिषीवहि वसिषीमहि। लुङि अवशिष्ट अवशिषाताम् अवशिषत अवशिष्ठाः अवशिषाथाम् अवसिध्वम् अवशिषि अवशिष्वहि अवशिष्महि। लृङि अवशिष्यत अवशिष्येताम् अवशिष्यन्त अवशिष्यथाः अवशिष्येताम् अवशिष्यध्वम् अवशिष्ये अवशिष्यावहि अवशिष्यामहि। एवं वस धातोः रूपाणि उक्तानि।
ग्रंथे कानिचन रूपाणि लिखितानि सन्ति। लटि लकारे वस्ते प्रथम पुरुषैकवचने, वस्से मध्यम पुरुषैकवचने, वध्वे मध्यम पुरुष बहुवचने। ववसे लिटि लकारे प्रथम पुरुषैकवचने, वसिता लुटि लकारे प्रथम पुरुषैकवचने। एतानि रूपाणि लिखितानि अन्यानि ऊहनीयानि। अग्रे धातुः वर्तते कसि गति शासनयोः। गतौ शासने च अर्थे अयं धातुः वर्तते। इदित् अस्ति। इकारस्य इति संज्ञा वर्तते। इदित्वात् इदितो नुम् धातोः इति नुम् आगमो भवति। तेन कंस इति धातुः भवति। नकारस्य अनुस्वारो भवति। कंस अस्मादेव धातोः कंस शब्दः सिद्ध्यति। कंसः भगवतो मातुलः। कृष्णः कंसं जघान। कंस धातोः रूपाणि लटि कंस्ते, कंसाते, कंसते, कंसे, कंसाते, कंध्वे। सकार लोपे नकारः अवशिष्टो भवति। नकारस्य अनुस्वारे पर सवर्णे धकारे परे नकारे भवति। उत्तम पुरुषे कंसे, कंसवहे, कंसमहे। लिटि लकारे कंस धातोः द्वित्वे अभ्यास कार्ये अभ्यासे ककारस्य कुहोश्चु इति चुत्वे चकारे अभ्यासे चर्च इति चर्त्वे चकारस्य चकारे एव। रूपाणि भवन्ति चकंसे, चकंसाते, चकंसिरे, चकंसिसे, चकंसाथे, चकंसिद्वे, चकंसे, चकंसिवहे, चकंसिमहे। लुटि सेठ धातुः वर्तते। इडागमो भविष्यति। कंसिता कंसितारौ कंसितारः, कंसितासे कंसितासाथे, कंसिताद्वे, कंसिताहे, कंसितास्महे, कंसितास्महे। लिटि कंसिष्यते, कंसिष्येते, कंसिष्यन्ते, कंसिष्यसे, कंसिष्येते, कंसिष्यद्वे, कंसिष्ये, कंसिष्यावहे, कंसिष्यामहे। लोटि कंस्ताम, कंसाताम, कंसताम, कंस्व, कंसाताम, कंध्वम, कंसै, कंसावहै, कंसामहे। लङि अकंस्त, अकंसाताम, अकंसत, अकंस्थाः, अकंसाथाम, अकंध्वम, अकंसि, अकंसवहि, अकंसमहि। विधिलिंगि कंसित, कंसियाताम, कंसीरन, कंसिथाः, कंसियाताम, कंसिध्वम, कंसीय, कंसिवहि, कंसिमहि। आशीर्लिंगि कंसिशिष्ट, कंसिशीयास्ताम, कंसिशीरन, कंसिशिष्ठाः, कंसिशीयास्थां, कंसिशीध्वं, कंसिशीय, कंसिशीवहि, कंसिशीमहि। लुङि अकंसिष्ट, अकंसिषाताम्, अकंसिषत, अकंसिष्ठाः, अकंसिषाथाम्, अकंसिध्वम्, अकंसिषि, अकंसिष्वहि, अकंसिष्महि। लृङि अकंसिष्यत, अकंसिष्येताम्, अकंसिष्यन्त, अकंसिष्यथाः, अकंसिष्येताम्, अकंसिष्यध्वम्, अकंसिष्ये, अकंसिष्यावहि, अकंसिष्यामहि। अग्रे कंस्ते, कंसाते, कंसते इति लटि लकारे प्रथम पुरुषे त्रीणि रूपाणि लिखितानि। अग्रे पंक्तिरस्ति अयम् अनिदित् इत्येके। एके आचार्याः वदन्ति यत् अयं धातुः इदित् नास्ति तर्हि कस वर्तते। कस गतिशासनयोः अकारस्य इति संज्ञा अस्ति। यदि इदित् नास्ति तर्हि नुमागमो न भवति। नुमागमाभावे कस धातोः रूपाणि भवन्ति।
कस्ते कसाते कसते लटी लकारे। लिटि चकसे चकसाते चकसिरे। लुटि कसिता कसितारौ कसितारः। लिटि कशिष्यते कशिष्येते कशिष्यन्ते। लोटि कस्ताम कसाताम कसताम। लङि अकस्त अकसाताम अकसत। विधिलिंगि कसीत कसीयाताम कसीरन। आशीर्लिंगि कशिशिष्ट कशिशियास्ताम कशिशीरन। लुङि अकशिष्ट अकशिषाताम अकशिषत। लृङि अकशिष्यत अकशिष्येताम अकशिष्यन्त इत्यादि। तालव्यांतोऽयम् अनिदित्। केषाञ्चित् मते अयं धातुः अनिदित् तु वर्तते एव सहैव नायं दन्त्यान्तः अपितु तालव्यांतः। तालव्यषकारः अन्तः कष कष धातुः वर्तते। तन्मते कीदृशानि रूपाणि भवन्ति? लटिलकारे प्रथमपुरुषैकवचने शपोलुकी कष धातोः तालव्यषकारस्य तकारे परे भ्रश्च भ्रश्च सृज मृज यज राज भ्राज छशां शः इति सूत्रेण तालव्यषकारस्य स्थाने मूर्धन्यषकारादेशे तद्योगे तकारस्य ष्टुत्वेन टकारे रूपं भवति कष्टे। कष्टे कषाते कषते। मध्यमपुरुषैकवचने कष से धातोः तालव्यषकारस्य मूर्धन्यादेशे तस्य मूर्धन्यषकारस्य षढोः कहसि इति ककारादेशे ककारात् परस्य प्रत्ययसकारस्य षत्वे कषयोगे क्ष इति रूपे कक्षे। कक्षे कषाथे कड्ध्वे। कष ध्वे षकारस्य भ्रश्च भ्रश्येति मूर्धन्यादेशे मूर्धन्यषकार योगे धकारस्य ष्टुत्वेन ढकारे मूर्धन्यषकारस्य जस्त्वेन ढकारे किं रूपं भवति? कड्ध्वे। एतानि रूपाणि लिखितानि सन्ति। कष्टे कषाते बहुवचने भवति कषते। मध्यमपुरुषे कक्षे मध्यमपुरुषैकवचने। कड्ध्वे मध्यमपुरुष बहुवचने। उत्तमपुरुषे कषे कष्वहे कष्महे। लिटि चकषे चकषाते चकशिरे। लुटि कषिता कषितारौ कषितारः। लिटि कशिष्यते कशिष्येते कशिष्यन्ते। लोटि कष्टां कषातां कषतां। कक्ष्व कषाथां कड्ध्वं। कषै कषावहै कषामहै। लुङि अकष्ट अकषाताम् अकषत। अकष्ठाः अकषाथाम् अकड्ध्वम्। अकषि अकश्वहि अकश्महि। विधिलिंगि कशीत कशीयातां कशीरन इत्यादीनि। आशीर्लिंगि कशिशिष्ट कशिशियास्तां कशिशीरन इत्यादीनि। लुङि अकशिष्ट अकशिषाताम् अकशिषत इत्यादीनि। लृङि अकशिष्यत अकशिष्येताम् अकशिष्यन्त इत्यादि रूपाणि भवन्ति। कष्टे कषाते कक्षे कड्वे। अग्रे धातुः वर्तते णिसि चुम्बने। चुम्बने अर्थे अयं धातुः इदित् वर्तते। इदित्वात् नुमागमो भवति। णोपदेशः धातुः अस्ति। धातोः आदे णकारस्य णोनः इति सूत्रेण नकारादेशो भवति। नुमि कृते नुमः नकारस्य अनुस्वारे धातुः भवति निंस। कः धातुः? निंस धातुः। निंस धातोः रूपाणि निंस्ते निंसाते निंसते। निंसे निंसाथे निन्ध्वे। सकारलोपे कृते नकारः अवशिष्यते। अग्रे निंसे निंसुमहे निंस्महे लटि रूपाणि। लिटि निनिंसे निनिंसाते निनिंसिरे निनिंसिषे निनिंसाथे निनिंसिद्वे निनिंसे निनिंसिवहे निनिंसिमहे। लुटि निंसिता निंसितारौ निंसितारः इत्यादीनि। लिटि निंसिष्यते निंसिष्येते निंसिष्यन्ते इत्यादीनि। लोटि निंस्तां निंसातां निंसतां। निंक्ष्व निंसाथां निन्ध्वं।
निंसै निंसावहै निंसामहै। लोटी रूपाणी उक्तानि अग्रे लङि अनिंस्त अनिंसाताम अनिंसत अनिंस्थाः अनिंसाथाम अनिंध्वम अनिंसि अनिंसुवहि अनिंस्महि। विधिलिंगी निंसित निंशियाताम निंसिरन इत्यादीनि। आशीर्लिंगी निंसिशिष्ट निंसिशियास्ताम निंसिशिरन इत्यादीनि। लुंगी अनिंशिष्ट अनिंशिषाताम अनिंशिषत इत्यादीनि। लिंगी अनिंशिष्यत अनिंशिष्येताम अनिंशिष्यन्त इत्यादीनि। आभरणकारस्तु तालव्यांत इति बभ्राम भ्रमो जातः। आभरण ग्रंथकारस्य कः भ्रमः यत् अयं धातुः दन्त्यान्तः नास्ति अपितु तालव्यांतः अस्ति। एतत् कथनं भ्रमरूपं। वस्तुतः अयं धातुः दन्त्यान्त एव वर्तते न तु तालव्यांतः। अतः न भ्रमितव्यम्। अग्रे अस्ति णिजि शुद्धौ। शुद्धौ अर्थे णिजि धातुः वर्तते। अयमपि इदित् अस्ति। अयमपि णोपदेशः अस्ति। णोनः इति णकारस्य मूर्धन्यस्य दन्त्यादेशो भवति। नुमि कृते नुमः नकारस्य अनुस्वारपर्शवर्णे रूपं भवति। धातुरूपं किं जायते निञ्ज। तस्य धातोः रूपाणि लटिलकारे प्रथमपुरुषैकवचने त प्रत्यये शपि शपो लुकि निञ्ज त। जकारस्य धात्ववयवस्य चोहुकुः इति कुत्वे गकारे झलि परे झल पर वर्तते तकारः। जकारस्य कुत्वेन गकारे गकारस्य खरिच इति चर्त्वेन ककारे। ककारे परे नुमः नकारस्य अनुस्वारे परसवर्णे नकारे। नकारे कृते रूपं जायते निङ्क्ते। अग्रे निङ्क्ते निञ्जाते निञ्जते निङ्क्षे सहसे आदेशे तत्रापि जकारस्य कुहोश्चुः न कुहोश्चुः नहीं चोहुकुः चोहुकुः इति कुत्वेन गकारे सकारे परे चर्त्वेन ककारे। नकारस्य अनुस्वारे परसवर्णे नकारे। ककारात् परस्य सकारस्य षत्वे कषयोगे क्ष इति रूपे निङ्क्षे इति रूपम्। निङ्क्षे निञ्जाथे निङ्ग्ध्वे निञ्जे निञ्जुवहे निञ्जुमहे। लिटि निनिञ्जे निनिञ्जाते निनिञ्जिरे इत्यादीनि। लुटि निञ्जिता निञ्जितारो निञ्जितारः। लिटि निञ्जिष्यते निञ्जिष्यते निञ्जिष्यन्ते। लोटि निङ्क्तां निञ्जातां निञ्जतां निङ्क्ष्व निञ्जातां निङ्ग्ध्वं निङ्ग्जै निङ्ग्जावहै निङ्ग्जामहै निञ्जै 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 निञ्जावहै निञ्जामहै। लङि अनिङ्क्त अनिञ्जाताम् अनिञ्जत अनिङ्क्थाः अनिञ्जाताम् अनिङ्ध्वम् अनिञ्जि अनिञ्जवहि अनिञ्जमहि। विधिलिंगी निञ्जित निञ्जीयातां निञ्जीरन् इत्यादि। आशीर्लिंगी निञ्जिशिष्ट निञ्जिशीयास्तां निञ्जिशीरन् इत्यादि। लुङि अनिञ्जिष्ट अनिञ्जिषाताम् अनिञ्जिषत इत्यादि। लिङि अनिञ्जिष्यत अनिञ्जिष्येताम् अनिञ्जिष्यन्त इत्यादीनि रूपाणि भवन्ति। कानि रूपाणि लिखितानि? निङ्क्ते लटि प्रथमपुरुषैकवचने निङ्क्षे मध्यमपुरुषैकवचने निञ्जिता षेट्कत्वं दर्शयितुं लुटि लकारे। अग्रे षिजि अव्यक्ते शब्दे अव्यक्ते वर्णप्रविभागरहिते शब्दे ध्वनौ अयं धातुः। अयमपि इदित् वर्तते। इदित्वात् नुमागमे नकारस्य अनुस्वारे परसवर्णे ञकारो भवति। धातुः भवति शिञ्ज। शिञ्ज धातोः रूपाणि यथा निञ्ज धातोः तथैव शिञ्ज धातोः। लटि लकारे प्रथमपुरुषैकवचने तथैव तद्वदेव शपि लुकि कृते
शपो लुकी कृते जकारस्य कुत्वेन गकारे गकारस्य चर्त्वेन ककारे ककारे परे नकारस्य अनुस्वारे परसवर्णे नकारे शिंक्ते इति रूपं शिंक्ते शिंजाते शिंजते शिंक्षे शिंजाते शिंगध्वे शिंजे शिंजवहे शिंजमहे लिटि शिशिंजे शिशिंजाते शिशिंजिरे लुटि शिंजिता शिंजितारो शिंजितारः लिटि शिंजिष्यते शिंजिष्येते शिंजिष्यन्ते लोटि शिंक्तां शिंजातां शिंजतां शिंक्ष्व शिंजातां शिंग्ध्वं शिंगजै शिंगजावहै शिंगजामहै। अग्रे लङि अशिंक्त अशिंजाताम अशिंजत अशिंक्था अशिंजाताम अशिंग्ध्वम अशिंजी अशिंजुवहि अशिंजमहि। विधिलिंगि शिंजित शिंजियाताम शिंजिरन शिंजिथा शिंजियाताम शिंजिध्वम शिंजिय शिंजीवहि शिंजीमहि। आशीर्लिंगि शिंजिशिष्ट शिंजिशियास्ताम शिंजिशिरन इत्यादि। लुङि अशिंजिष्ट अशिंजिशाताम अशिंजिशत इत्यादि। लृङि अशिंजिष्यत अशिंजिष्यत अशिंजिष्येताम अशिंजिष्यन्त इत्यादि। अग्रे वर्तते पीजी वर्णे अयमपि इदित् अस्ति यदुक्त्वा तथैव नुमागमे नकारस्य अनुस्वारे परसवर्णे पिञ्ज धातुः अस्ति वर्णे अर्थे वर्तते स्वंपर्चने इत्येके केचन वदन्ति अस्य धातोः अर्थः वर्तते संपर्चनम्। यह अर्थः प्रिचि संपर्चने इति धातोः वर्तते। उभयत्र इति अन्ये केचन वदन्ति वर्णे अर्थे अपि वर्तते संपर्चने अर्थे अपि वर्तते अवयवे इत्यपरे। अन्येषां मते अयं धातुः अवयवकरणे अर्थे वर्तते अव्यक्ते शब्दे इतीतरे। अन्येषाम् अर्थे अयं धातुः पूर्वधातुवत् अव्यक्ते शब्दे अर्थे वर्तते। रूपाणि अस्यापि पीजी धातु शिजी धातुवदेव भविष्यन्ति। कानि रूपाणि लटि लकारे प्रिंक्ते प्रिंजाते प्रिंजते प्रिंक्षे प्रिंजाते प्रिंगध्वे प्रिंजे प्रिंजवहे प्रिंजमहे। लिटि पप्रिंजे पप्रिंजाते पप्रिंजिरे पप्रिंजिषे पप्रिंजाते पप्रिंजिध्वे पप्रिंजे पप्रिंजिवहे पप्रिंजिमहे। किम् पिंज धातुः अस्ति अस्माभिः प्रिजि धातोः रूपाणि उक्तानि पिपिञ्जे स अग्रे प्रिजि इत्येके इत्यपि लिखितं वर्तते तस्य प्रिज धातोः रूपम् उक्तं। किं पिपिञ्जे पिपिञ्जाते पिपिञ्जिरे पिपिञ्जिषे पिपिञ्जाते पिपिञ्जिध्वे पिपिञ्जे पिपिञ्जिवहे पिपिञ्जिमहे। लुटि पिञ्जिता पिञ्जितारो पिञ्जितारः इत्यादि। लिटि पिञ्जिष्यते पिञ्जिष्येते पिञ्जिष्यन्ते इत्यादि। लोटि पिंक्तां पिंजातां पिंजतां पिंक्ष्व पिंजातां पिंग्ध्वं पिंजै पिंजावहै पिंजामहै। लङि अपिंक्त अपिंजाताम अपिंजत अपिंक्था अपिंजाताम अपिंग्ध्वम अपिंजि अपिंजवहि अपिंजमहि। विधिलिंगि पिंजित पिंजियातां पिंजिरन इत्यादीनि। आशीर्लिंगि पिंजिशिष्ट पिंजिशियास्तां पिंजिशिरन इत्यादीनि। लुङि अपिंजिष्ट अपिंजिशाताम अपिंजिशत इत्यादीनि। लृङि अपिंजिष्यत अपिंजिष्येताम अपिंजिष्यन्त इत्यादीनि। प्रिजि इत्येके केषाञ्चित् मते पीजि इत्यस्य स्थाने प्रिजि इति वर्तते। तत्र पकारोत्तरम् इकारः वर्णः अत्र पकारोत्तरं ऋडिकारः वर्णः। इदित्वात् नुमागमे अनुस्वार परसवर्णे प्रिंज धातुः तस्यापि रूपाणि तथैव भविष्यन्ति। लटि प्रिंक्ते प्रिंजाते प्रिंजते प्रिंक्षे प्रिंजाते प्रिंगध्वे प्रिंजे प्रिंजवहे प्रिंजमहे। अस्यैव रूपाणि लिटि उक्तानि। पप्रिंजे पप्रिंजाते पप्रिंजिरे पप्रिंजिषे पप्रिंजाते पप्रिंजिध्वे पप्रिंजे पप्रिंजिवहे पप्रिंजिमहे। लुटि प्रिंजिता प्रिंजितारो प्रिंजितारः इत्यादि। लिटि प्रिंजिष्यते प्रिंजिष्येते प्रिंजिष्यन्ते इत्यादि। लङि लोटि लोटि प्रिंक्तां प्रिंजातां प्रिंजतां प्रिंक्ष्व प्रिंजातां प्रिंग्ध्वं प्रिंजै प्रिंजवहै प्रिंजमहै। लङि अप्रिंक्त अप्रिंजाताम अप्रिंजाताम अप्रिंजत अप्रिंक्था अप्रिंजाताम अप्रिंग्ध्वम अप्रिंजि अप्रिंजवहि अप्रिंजमहि। विधिलिंगि प्रिंजित प्रिंजियातां प्रिंजिरन इत्यादि। आशीर्लिंगि
प्रिंजिशिष्ट प्रिंजिशीयास्तां प्रिंजिशीरन् इत्यादि। लुङि अप्रिंजिष्ट अप्रिंजिष्यत इत्यादि। अप्रिंजिष्ट अप्रिंजिष्ट अप्रिंजिशाताम अप्रिंजिशत इत्यादि। लृङि अप्रिंजिष्यत अप्रिंजिष्यताम अप्रिंजिष्यन्त इत्यादि भवतु। अत्रैव पाठविरामः क्रियते। ओम शांति शांति शांति।